पुष्पभान् प्रजावान् पशुमान् भवति चंद्रमावा अपां पुष्पं पुष्पभान् प्रजावान् पशुमान् भवति एवं वेधा योपामायतनं वेधा आयतनवान् भवति पुष्पैः पूजयामि योपां योपामायतनं वेधा आयतनवान् भवति चंद्रमावा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति दशपूर्वेषां दशापरेषां मध्वंशानां मातृवंशानां यस्मादस्माश्वं मेत्य आताः शान्तिं प्रयत्नమే కొద్దిగా ఒక పెద్ద వేషం తీసుకోమను స్వామివారికి అమ్మవారికి కన్యాదార కట్నం తీసు మధ్వంశానాం మాతృవంశానాం నిత్య నివాసన అవాప్యర్థం